कनकधारास्तोत्रम् अंगं हरे पुलकभूषणमाश्रयन्ते भृङ्गाङ्गदेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरमाङ्गलीला मङ्गल्यदास्तु मम मङ्गलदेवतायाः मुग्धा मुहुर्विदति वदने मुरारे प्रेमत्र प्रणिहितानि गतागतानि मालादशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागर सम्भवायाः विश्वामरेन्द्रपदवीभ्रमदानदक्षम् आनन्दहेतुरधिकं मधुविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहो नरमिन्दिरायाः आवीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिवेशमनङ्कतन्त्रम् आकेकरस्थितकनीनकपद्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयङ्गनायाः बायन्तरे मधुजितश्रितकौस्तुभेयाः हारावली हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणं वाहतु मे कमलालयायाः कालाम्बुदा ललितकोरसिकैटभारे धाराधरे सुरतियातरिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिर्भद्राणि मे दिशतु भार्गवनन्दनायाः प्राप्तं पदं प्रथमतः खलु यत्प्रभावान् माङ्गल्यभाजि मधुमाखिनि मन्मथेन मय्यापतेत्तदिह मन्धरमेक्षणारधं मन्दालसञ्च मकरालयकन्यकायाः दद्यादयानुपवनो रविणाम्बुधाराम् अस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मधर्मपनीयचिराय दूरान्नारायण प्रणयनीनयनाम्बुवाः इष्टाविशिष्टमतयोऽपि मया दयाद्रादृष्टा त्रिविष्टपदमं सुलभं लभन्ते दृष्टिः प्रहष्टकमलोदरदीप्तिरीष्टां पुष्टिं कृपीश्च मम पुष्करविष्टरायाः गिरदेवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभीति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तुरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभृत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकले नन्दनानि साम्राज्यदान विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरण्योदतानि मामेव मातर्निशं कल्यन्तु मान्यैः यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पद सन्तनेति वचनाङ्गमाने सै त्वां मुरारीरदेश्वरीं भजे सरसीजनिलये सरोजहस्ते धवलतमांशुगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे
विभुवन भूति करी प्रसिद्ध मह्यम दिग्ध स्थिति कनक कुंभ मुखावसृष्टम स्वर्वाहिनी विमल चारु जल प्लुतांगे प्रातर्नमामि जगदां जननीं अशेष लोकादिनाथ गणयन्ताब्धिपुत्रीं कमले कमलाक्षवल्लभेतं करुणापूरतरङ्गितैरपाङ्गै अवलोक्य मां किञ्चनानां प्रथमं पात्रं कृत्रिमं दयायाः स्तुवन्ति स्तुतिभूमिरन्वहं त्रैमयीं त्रिभुवन्मातरं रमां गुणाधिका गुरुधर भाग्यभागिनी भवन्ति ते बुधभाविताशयाः सुवर्णधारा सूत्रं जयशङ्कराचार्य निर्मितं त्रिसन्ध्यं य पठे नित्यं स कुबेर समो भवेत् इति श्रीशङ्कराचार्य विरचितं कनकधारा स्तोत्रं सम्पूर्ण महालक्ष्मी मात की जय।